श्रीमते रामानुजाय नमः। अतिमानुषस्तवः श्रीवत्सचिह्नमिश्रेभ्यो नमोक्तिमधीमहे। यदुक्तयस्त्रैकण्ठे यान्ति मङ्गलसूत्रताम्। अतिमानुषशीलवृत्तवेषैरतिवृत्तामरविक्रमप्रतापैः अतिलङ्घितसर्वलोकसाम्यं वरये वैष्णववैभवावतारम्। श्रेयः किरन्तु किरणाश्चरणारविन्दनिष्यन्दमानमकरन्दरसौघदेश्याः। तज्जाश्रुतेर्मधुन उत्सैति प्रतीताः मङ्गल्यरङ्गनिलयस्य परस्य धाम्नः। श्रेयः किरन्तु किरणाश्चरणारविन्दनिष्यन्दमानमकरन्दरसौघदेश्याः। तज्जाश्रुतेर्मधुन उत्सैति प्रतीताः मङ्गल्यरङ्गनिलयस्य परस्य धाम्नः। श्रीमत्पराङ्कुशमुनीन्द्रमनोनिवासात् तज्जानुरागरसमज्जनमञ्जसाप्य अद्याप्यनारत तदुत्थितरागयोगम् श्रीरङ्गराजचरणाम्बुजमुन्नयामः। वज्रध्वजाङ्कुशसुधाकलशातपत्र पङ्केरुहाङ्कपरिकर्मपरीतमन्तः। आपादपङ्कजविशृङ्खलदीप्रमौलेः श्रीरङ्गिणश्चरणयोर्युगमाश्रयामः। श्रीरङ्गराजचरणौ प्रणुमो ययोः खलु एकस्त्रिविक्रमविधौ वसुधामशेषाम्। व्यक्रंस्तसाचलकुलामपि विप्रकीर्ण स्थूलावलग्नसिकतामिव निर्नतोच्छम्। ज्ञानं बलं विपुलमीशनवीर्यशक्ति तेजांसि च त्रियुगभूयमुपागतानि। पूर्णानि षट्च परिगृह्य भवंश्चतुर्धा भक्तं जनं त्वमनुजग्रहितानुरागात्। एकान्तमङ्गलगुणास्पदमस्तहेयम् नित्यं पदं तव यतस्तत एव देव। आम्नायते तदिह विश्वविरूपरूपं तेनैव नन्विदमशब्दमरूपमाहुः। शब्दादिहेयमिह गोचर इन्द्रियाणां तत्प्रत्यनीकविभवंस्त्वमतीन्द्रियोऽसि। तेनैव तेन बत दर्शनमस्ति किञ्चित् वाचो धियश्च तत एव न गोचरोऽसि। एवं स्थिते त्वदुपसंश्रयणाभ्युपायो मानेन केनचिदलप्स्य तनोपलब्धम्। नो चेदमर्त्यमनुजादिषु योनिषु त्वम् इच्छाविहारविधिना समवातरिष्यः। शीलः क एष तव हन्तदयैकसिन्धो क्षुद्रे पृथक् जनपदे जगदण्डमध्ये। क्षुदीयसोऽपि हि जनस्य कृते कृती त्वम् अत्रावतीर्यमनुलोचनगोचरो भूः। यं पातकात् सुवहतोऽप्युदधारयस्त्वम् त्वत्पादवारिपरिपूतशिराश्च योऽभूत्। तं वन्दसे किल ततश्च वरं वृणीषे क्रीडाविधिर्बत विलक्षणलक्षणस्ते। क्रीडाविधेः परिकरस्तव यातु माया सा मोहिनी न कतमस्य तु हन्त जन्तोः। हैमर्त्यसिंहवपुषस्तव तेजसोऽंशे शम्भुर्भवन् हि शरवः शलभो बभूव। यस्यात्मतां त्रिपुरभङ्गविधावधास्त्वं त्वच्छक्तितेजितशरो विजयी च योऽभूत्। दक्षक्रतौ तु किल तेन विनिर्जितस्त्वं युक्तो विधेयविषयेषु हि कामचारः। मुग्धः शिशुर्वटतले शयितोति तन्वा तन्वा जगन्ति बिभृषे स विकासमेव। ऐषीमिमां तु तव शक्तिमतर्कितव्याम् अव्याजतः प्रथयसे किमिहावतीर्णः। ब्रह्मेश मध्यगणना गणनार्कपङ्क्तौ इन्द्रानुजत्वमदिते स्तनयत्वयोगात्। इक्ष्वाकुवंश यदि वंशजनिश्च हन्त श्लाघ्यान्यमुन्यनुपमस्य परस्य धाम्नः। त्वन्निर्मिता जठरगा च तव त्रिलोकी
किं भीक्षणाद्यमृते भवता दुरापाम् मध्ये कदा तु न विचक्रमिषे जगच्चेत् त्वद्विक्रमैः कथमिव श्रुतिरञ्चिता स्यात्। एतत् कथं कथयन्मथितस्त्वयासौ हित्वा स्वभावनियमं प्रथितं त्रिलोक्याम्। अश्वाप्सरो विषसुधा विदुपारिजात लक्ष्म्यात्मना परिणतो जलधिर्बभूव। पृच्छामि किञ्चन यदा किल राघवत्वे माया मृगस्य वशगो मनुजत्वमौध्यात्। सीता वियोग विवशो न च तद्गतिज्ञः प्रादास्तदा परगतिं हि कथं खगाय। अक्षुण्णयोगपथमग्र्यहतं जटायुं तिर्यञ्चमेव बत मोक्षपथे नियोक्तुं शक्नोषि वेत्सि च यदा स तदा कथं त्वं देवीमवाप्तुमनलं व्यथितो विचिन्वन्। सालान् हि सप्त सगिरीं सरसातलान्यान् एकेषु मन्दजवतो निरपत्रयस्त्वं तेष्वेकविव्यथन खिन्न कपि प्रणुन्नं शाखामृगं मृगयसे स्म कथं सहायम्। दासः सखा समभवत् तव यः कपीन्द्रः तद्विद्विषं कपिममर्षवशाद्विघांसुः। त्वत्स्नेहविक्लवधियं तमिमं कपीन्द्रं विस्रम्भयन् सपदि सालगिरीन विध्यः। यद्वा मृगं मृगयुवन् मृगयापदेशात् छन्नो जघन्धनतु शत्रुवदाभिमुख्यात्। तद्युक्तमेव तव राघववंशजस्य तिर्यक्षुणैव हि विपक्षतयोपचारः। मानुष्यकाचरितमाचरितुं प्रवृत्तो देवातिदं चरितमङ्ग किमङ्ग्यकर्षीः। यत्सागरे बतव बन्दिथनाथसेतुं शैलैः प्लवङ्गमसमिङ्गितसम्प्रणुन्नैः। यो विक्रमेण मनुजत्वविभूषणेन देवं वरं वरुणराजमजव्यज्येष्ठाः कृत्वोपदां दशरथं विधिरुद्रमुख्यैः। देवैः स्तुतश्च सखिलेन्द्रजिताजितोऽसी अभ्युन्नतेरिथजिगेथ न राक्षसेन्द्रं नैवास्य जज्ञिथ यदा च बलाबलं त्वं निःसंशयः सपदि तस्य पदेभ्यषिञ्चः। तस्यानुजं कथमिदं हि विभीषणं च त्वं दक्षिणस्य निवसन्नुदधेस्तटेऽपि दूरान्तरोत्तरपयोधि महान्तरीपे। दैत्यां निजैकशरपारणयं किमेतां लङ्कां स्थितोऽत्र कुरुषेण किल स्म भस्म। यत्तादृशागसमरिं रघुवीरवीक्ष्य विश्रम्यतामिति मुमोचितमुग्धमाजौ। कोऽयं गुणः कतरकोटिगतः कियान् वा कस्य स्तुतेः पदमहो बत कस्य भूमिः। एतेन वै सुविदितो भवदिन्द्रशत्रोः मायास्त्रबन्धननिबन्धनजो विमोहः। यल्लक्ष्मणस्त्वदनुजोरिपुशक्तिमुग्धः शत्रोर्गुरुर्हनुमतस्तु लघुत्वमाप। हा हन्त हन्त भवतश्चरणारविन्द द्वन्द्वं कदा विषयी भविता ममाक्ष्णोः। योऽहं निरर्गलविनिर्गलदन्धकारैः वृक्षैस्तृणैश्च सुलभं समयं व्यतीतः। वंशं रघोरनुजिघृक्षुरिहावतीर्णः दिव्यैर्ववर्षित तथात्र भवद्गुणौघैः। त्वत्सन्निधिप्रभव शैत्यजुषो यथा हि वृक्षाश्च तान्तिमभजन्त भवद्वियोगे। ये धर्ममाचरितुमभ्यसितुं च योगं बोद्धुं च किञ्चन न जात्वधिकारभाजः तेऽपि त्वदाचरितभूतलबन्धगन्धात् बन्धादिगाः परगतिं गमितास्तृणाद्याः। तादृग्गुणो ननु बभूविथ राघवत्वे यस्तावकं चरितमन्वहमन्वभुङ्क्त सात्रैव हन्त हनुमान् परमां विमुक्तिं बुद्ध्वा वधूय चरितं तव सेवतेऽसौ।
यस्त्वं कृतागसमपि प्रणति प्रसक्तं तं वायसं परमया कृपया क्षमिष्ठाः तेनैव मादृशजनस्य महागसोऽपि युक्तं समाश्वसनमित्युपधारयामि सापूतनाशकटमर्जुनयोश्च युग्मं बाल्योचितान्यपरचेष्टितविष्फुलिङ्गे यस्यालभन्तशलभत्वमहो निगूढां सत्वं व्रजेव वृदिषे किल कंसभीत्यां पश्यत्सु सूरिषु सदा परमं पदं ते देव्या श्रिया सह वसन् परया विभूत्या योगेन योगनिरतैः परिमृग्यमाणः किं त्वं व्रजेषु नवनीतमहोऽव्यमुष्णाः यं दुर्ग्रहं सुमनसो मनसापि नित्यं बन्धच्छिदं परममीशमुदाहरन्ती दम्नानि बद्धैति शुश्रुमतं भवन्तं नालम्बभूविधवतश्लसनायतस्य ऐषं हि शैशवमपि व्यतिवेलखेलं यत्पूतनाशकटमर्जुनयोश्च युग्मं बाल्योचितान्यपरसाचि विचेष्टितेन हन्तालभन्तशलभायितमोजसस्ते सत्येव गव्यनिवहे निजधाम्नि भूम्ना पर्यन्तसद्मसु किमर्थमचूचुरस्त्वं मुष्टं च किं व्यजघटो घटशेषमग्रे गोपीजनस्य परिहासपदं किमासीः यन्नामनाथनवनीतमचूचुरस्त्वं तच्छादनाय यदि ते मतिराविरासीत् किं मुग्धदिग्धममुना करपल्लवं ते गात्रे प्रमृज्य निरगाः किल निर्विशङ्कः त्वामन्यगोपगृहगव्यमुषं यशोदा गुर्वी त्वदीयमवमानमृष्यमाणा प्रेम्णा सदामपरिणामजुषा बबन्ध तादृन्नते चरितमार्यजनाः सहन्ते मात्रा यदि त्वमसि दामनि सन्निबद्धः तच्छ्राविणां मुदितचाक्षुषनिर्झराणां बध्नासि हन्त हृदयं भगवन् कुतस्तत् सर्वो हि वश्य विषये विवृणोति वीर्यं कान्तालकान्तममलं कमलायताक्षम् उद्भ्रूविलासमुदितस्मितमुन्नसं च वक्त्रं वहन् परमगोपगृहेषु किं त्वं गोपीमनांसि नवनीतमुताभ्यमोषीः सर्वं गुणाय गुणिनामिति सत्यमेतत् यत्खलु विहेतरजने मलिनत्वहेतुः यद्गोपवेशविनिवेशनमुत्तमं ते गोपालनं च गणयन्ति गुणं गुणेषु गोपालपोतकतया निभृतं धरित्रीम् आवस्तु कामैव सन्नपि बाललौल्यात् ऐन्द्रं निहत्यमहमद्रिमथो दधानः किं तस्थिषे सुरगणाय सवासवाय वेणुक्वणप्रणयिनि त्वयि लोकनाथ बृन्दावनं चरणसञ्चरणैः पुनाने पवास्तदावनभुवः किल कीदृशस्ते त्वद्गीतसिक्तसि कथासु वसुन्धरासु धन्यै श्रुतं तदिह तावकरासकाले गीतेन येन हि शिलाः सलिलां बभूः पञ्चापि किञ्च परिवृत्तगुणानि भूतानि उर्वीकृशानुमरुदम्बरशम्बराणि तेभ्यः कृती न किल कश्चिदिहास्ति ये वै रासोत्सवोत्सुकधियस्तव काननान्ते वेणुस्वनश्रुतरसौघपरिप्लुतान्ते स्वे सृक्वणीरसनयालिहुर्भुजङ्गाः अम्बोदनीलमरविन्ददलायताक्षं पिञ्चावतं समुररीकृतवेणुपाणिं त्वां गोपवेशपरिकर्मितकायकान्तिं धन्यास्तदा ददृशुरुन्मथितान्यभावाः गोवर्धनो गिरिवरो यमुना नदी सा बृन्दावनं च मथुरा च पुरी पुराणी अद्यापि हन्त सुलभा कृतीनां जनानां
एते भवत् चरणचारजुषः प्रदेशाः वृन्दावने स्थिरचरात्मककीटदूर्वा पर्यन्तजन्तु निचयेवतये तदानीम् नैवालभामहिजनिं हतकास्तयेते पापाः पदं तव कदा पुनराश्रयामः हा जन्मतासु सिकतासु मया न लब्धम् रासे त्वया विरहिताः किल गोपकन्याः यास्तावकीन पदपंक्ति जुषो जुषन्त निक्षिप्य तत्र निजमङ्गमनङ्गतप्तम् आचिन्वतः कुसुममन्द्रिसरोरुहं ते ये भेदिदेव वनस्पतयो लतावा अद्यापि तत्कुलभुवः कुलदैवतं मे वृन्दावनं मम धियं च सनाथयन्ति यत्त्वत्प्रियं तदिह पुण्यमपुण्यमन्यत् नान्यत्तयोर्भवति लक्षणमत्र जातु धूर्तायितं तव हि यत्किल रासगोष्ठ्यां तत्कीर्तनं परमपावनमामनन्ति या कंसमुख्यनृपकीटनिबर्हणोत्थां सा निर्जितत्रिजगतस्तव नैव कीर्तिः गोपालनादि यदिदं भवदीय कर्मेति आर्द्रीकरोति विदुषां हृदयं तदेतत् गोपालवेषपरिकर्मपरावरेशं यन्नामधाम परमं तमसः परस्तात् तत्पिञ्चलाञ्चनसुधामधृतोपवीतं गोधूलिधूसरितकुन्तलमन्तरास्ताम् यद्वै जरासुरभयाद् विपला यथास्त्वं तच्चेन्मनुष्यचरितानुविधानजं ते तर्हि त्रिलोकगुरुमीश्वरमीश्वराणां बाणाहवे किमिति शम्भुमजृम्भयस्त्वं जातं कुतस्तदकृतज्ञविचेष्टितं ते पुत्रीयया किल वरं बभृषे वृषाङ्कात् अक्षेषु सक्तमतिना च निरादरेण वाराणसी हरपुरी भवता विदग्धा सञ्जीवयन्नपि मृतं सुतमुत्तरायाः सान्दीपनेश्चिरमृतं सुतमानयन् च धाम्नो निजाद्विजसुतान् पुनरानयन् वा स्वामेव तां तनुमहो कथमानयस्त्वम् अद्यापि नास्त्युपरतिः त्रिविधापचारात् पापः परे निपतितोऽस्मि तमस्य पारे एतादृशोऽहमगतिर्भवतो दयायाः पात्रं त्वदीयचरणौ शरणं प्रपद्ये विस्रम्भणं त्वयि न यद्यपि मेऽस्ति नापि श्रद्धा यथोक्तवचनार्थगता तथापि वाचं त्विमां सकृदथाप्यसकृन्मयोक्तां सत्यां कुरुष्व दयैव दयैकसिन्धो पापीयसोऽपि शरणागतिशब्दभाजो नोपेक्षणं मम तवोचितमीश्वरस्य त्वज्ञानशक्तिकरुणासु सतीषु नैव पापं पराक्रमितुमर्हति मामकीनम् पापीयसोऽपि शरणागतिशब्दभाजो नोपेक्षणं मम तवोचितमीश्वरस्य त्वज्ञानशक्तिकरुणासु सतीषु नैव पापं पराक्रमितुमर्हति मामकीनम् इति श्री अतिमानुषस्तवः समाप्तः।